अफलाकाङ्क्षिभिर्यज्ञः विधिदृष्टो य इज्यते यष्टव्यमेवेति मनः समाधाय स सात्विकः। अफलाकाङ्क्षिभिर्यज्ञः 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 विधिदृष्टो य इज्यते विधिदृष्टो य इज्यते विधिदृष्टो य इज्यते यष्टव्यमेवेति मनः यष्टव्यमेवेति मनः यष्टव्यमेवेति मनः समाधाय स सात्विकः समाधाय स सात्विकः समाधाय स सात्विकः। अफलाकाङ्क्षिभिर्यज्ञः विधिदृष्टो य इज्यते अफलाकाङ्क्षिभिर्यज्ञः विधिदृष्टो य इज्यते अफलाकाङ्क्षिभिर्यज्ञः विधिदृष्टो य इज्यते यष्टव्यमेवेति मनः समाधाय स सात्विकः यष्टव्यमेवेति मनः समाधाय स सात्विकः यष्टव्यमेवेति मनः समाधाय स सात्विकः। अफलाकाङ्क्षिभिर्यज्ञः विधिदृष्टो य इज्यते यष्टव्यमेवेति मनः समाधाय स सात्विकः। अफलाकाङ्क्षिभिर्यज्ञः विधिदृष्टो य इज्यते यष्टव्यमेवेति मनः समाधाय स सात्विकः। अफलाकाङ्क्षिभिर्यज्ञः विधिदृष्टो य इज्यते यष्टव्यमेवेति मनः समाधाय स सात्विकः।